श्रीशिवमहेन्नस्तोत्रं श्रीपुष्पदन्तोवाचः महीम्न परं ते परमविदुषो यद्य स दिशि सुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिर तावाच सर्वस्वमतिपरिणा मा वदि मा गिणन् मापि स स्तोत्रे हरनिरपवादपरिकर अतीतपन्थानं तव च महिमा वाङ्मनसयो रतद्व्यावृत्यायं चकितमविधति श्रुतिरपि शकस्या स्तोतव्यः कतिविधगुणा कस्य विषय पदेत्वर्वाचिनि पतति न मनः कस्य न मधुस्पीता वाच पारममामृतं तव ब्रह्मन् किं वा गपिसुरगुरो विस्मयपदं ममात्वितां वाणीं गुणकथनपुण्येन भवता पुनामीत्यर्तेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता कवीश्वर्यं यत जगदुदय रक्षप्रलयकृत् त्रैवास्तु व्यास्तं त्रिषु सुगुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणि यामरमणिं विहन्तुं व्याक्रोषिं विदधत इहैके जडधिया किमि हा किं काया शकालोकी मुपाया श्रीभोवनम् किमाधारु धाता जे के मोपादा न इतिचा अतर्केश्वर यै त्वय यावान सारा दोस्तो हाता धिया कोतर कोयम मोहाय जगता अजन्मानो लोका केमावायववंतोपि जगता मधीष्टातारम किं भावा विधिराना

त्यमरवरसंशीरतयि मे त्रैसाख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदापथ्यमिति च रुचीनां वैचित्या द्विजुकुटिलनानां पतजुषां नृणामेको गम्यास् त्वमसि पयशामणव महोक्षा खड्वाङ्गं परसुरजिनं भस्मपणिनः कपालं चीति तव वरदतन्त्रोपकरणम् सुरास्तां तां वृद्धिं ददति च भवद्भ्रूप्रणहितं नहि स्वात्मा रामं ऋषयमृगतृष्णा भ्रमयति ध्रुवं काश्चि सर्वं सकलमपरस्त्वा ध्रुवमिदं प्रोध्रोभ्या ध्रोभ्य जगति गदतिभ्यस्तविषयि समास्ते पेतास्मिन् पूरा माता न तेर्वीस्मितायि वा ीहिमि त्वां न खलु ननुधीष्टा मुखरता तवैश्वर्यं यत्नाद् यदुपरिभिरञ्चो हरिरधा परीचितुं याता वनलमनल स्कन्धवपुषः ततो भक्ति श्रद्धा भरु भरगुरुगिणान् भ्याङ्गिरिशयद् स्वयं तास्ति ताभ्यां तव किमनुवृत्ति न फलति अयात्नादापाध्या त्रिभुवनमवीराव्यतिकरं दशासु यद्बाहु न वितरणकण्डोपरवशान् शिरापद्माश्रीणि रचितचरणाम्भोरुह बलिश्रायास्त्वाद्भक्